अक्षन्नमीमदं तहिव प्रिया अधोगता अतोगत स्वभानव विप्रानविष्टयाम तेजो जान्विन्द्रते हरिः अक्षतानि समर्पयामि अखधेः प्रतिमोदध्वं पुष्पवतेः प्रसोवरेः अस्वायिव सजित्वरेर्विरुधः पारैष्णवः पुष्पं समर्पयामि बिल्वपत्र अम्मा नमो बिल्मिले च कवचिने च नमो मृमिले च वरोधिने च नमः श्रुताय च श्रुतसेनाय च नमः तुतुभ्याय च हनन्याय च बिल्वपत्रं समर्पयामि काण्डात् काण्डात् प्ररोहन्ते परुखा परुखस्परे एवान दुर्वे प्रतन सहस्रेण शतेन च दुर्वाङ्कुरान् स्वरितान् मङ्गलप्रदान् आनीतास् पूजार्थं ग्रहाण परमेश्वर अग्रे तनोरसिवा च विसर्जनं देववीतये त्वं गृह्णामि बृहद्ग्रावासि वनस्पतयः सहित